मां देवगणः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्पराम्। परम सम्माननीयाः व्यासश्री परिवारस्य महामान्याः सदस्याः संस्कृत मातुः सुरक्षार्थं दत्तप्राणाः तलस्पर्शि विद्वांसः आनन्दस्य अयं विषयः यत् अद्य व्यासश्री परिवार पक्षतः 100 व्याख्यानानां समापनानन्तरं पुनश्च अधिकतया एव आधुनिक काव्यस्य उपरि चर्चा भविष्यति। कथमिति चेत् बहवः विद्वांसः अस्माभिः सह संयुक्ताः सन्ति येषां मुखारविन्दात् यदि आधुनिक काव्यमयी सरस्वती नागमिष्यति तर्हि अस्माकं लक्ष्य साधनं न स्यात्। अपरं च भगवती सरस्वती अहमहमिकया एव आगत्य वदति यत् मम बहवः सारस्वतपुत्राः सन्ति तेषां मुखारविन्दात् किञ्चित् एव काव्यमधु आगच्छति इति। अतः यातेपि शतव्याख्याने पुनश्च अस्माकं व्याख्यानद्वयं व्याख्यानत्रयं वा भविष्यति। तदनन्तरं पुनश्च वयं गमिष्यामः भारतीय ज्ञान परम्परां प्रति। अस्मिन् क्रमे इदानीं तु भगवतः शिवस्य मासः प्रचलति। तत्रापि स्वयमेव शिवस्वरूपः नारायणस्वरूपः अस्माकं भगवान् जगन्नाथः तस्य कृते भक्तिपुष्पाञ्जलिं श्लोकात्मकं भक्तिपुष्पाञ्जलिं समर्प्य वयं तावत् कार्यक्रमस्य प्रारम्भं कुर्मः। नीलाद्रिनीलाभवलाहकोऽयं पद्मातडित् सुन्दरगात्रनाथः गोपाङ्गना पुष्पसरोस्महारी भायात् चिदंसे भवतप्तनृणाम् आयात् चिदंसे भवतप्तनृणाम्। तर्हि अनेनैव प्रकारेण मङ्गलम् उपस्थाप्य इदानीम् अहं तावत् वदामि अस्माभिः सह अद्य ये संयुक्ताः सन्ति बहु दिनात् एव इमे प्रतीक्षिताः आसन् आचार्यः प्रोफेसर राम विनय सिंह महोदयः। प्रोफेसर राम विनय सिंह महोदयः भारतस्य लब्धप्रतिष्ठ संस्कृत कविवरेषु अन्यतमाः पुनश्च अलङ्कारशास्त्रे गवेषकेषु अन्यतमाः भवन्ति। ते तु काशी परम्परायामेव सम्यक्तया अध्ययनं विधाय इदानीं डेहराडून् मध्ये DAV PG कॉलेज इत्यत्र एव ते कार्यरताः सन्ति। अद्य तेषां मुखारविन्दात् वयं तावत् भारतस्य लब्धप्रतिष्ठ सारस्वत साधकानाम् आचार्य जानकी वल्लभ शास्त्रिणां काव्येषु गवेषणाधारा यति अस्ति कुत्र अवशिष्टा अस्ति अस्मिन् सम्पर्के वयं तावत् पर्यालोचनं करिष्यामः। कार्यक्रमस्य संयोजकः भवन्ति रायगंज विश्वविद्यालयस्य महामान्याः आचार्याः प्रशांत कुमार महला महोदयाः, अस्माकम् अध्यक्षः भारतायनं विश्वायनं प्रमुख काव्यानामेव कर्तारः आचार्य हरिकृष्ण सत्पति महोदयः स्वागत संभाषणार्थम् आगच्छन्ति। अस्माकं प्रमोद चंद्र मिश्र महोदयः संगणक मध्ये आनीय कथञ्चिदपि यूट्यूब मध्ये स्थापयितुं दत्तप्राणः विश्वनाथ महतो महोदयः अपि च सहृदयत्वेन भारतस्य लब्धप्रतिष्ठ विश्वविद्यालयेषु प्रत्येक राज्येषु समागताः आचार्य प्रवरः गवेषकाः मार्गदर्शकाश्च।
अस्मिन् क्रमे बहवः विद्वांसः पुदुचेरीत चक्रधर महोदयाः सन्ति। अस्माकम् अतनुवाड्य रायगन्तः अस्ति, गतिकृष्णमहोदयः झारखण्डतः अस्ति, दिल्लीतः विश्वनाथ अस्ति। अनेनैव प्रकारेण भवन्तः सर्वमेव दुर्गाशरणरथ महोदयः शृङ्गेरीतः अस्ति, फरीदामुल्ला अस्माकं पश्चिमबङ्गतः अस्ति, पूर्णचन्द्र उपाध्याय महोदय राजस्थानतः सन्ति, शीश मोहम्मद महोदय, शोभा मण्डल, विमलेन्दु कुमार प्रमुखाः एव सन्ति, अन्येपि आगच्छन्तु। इदानीं तर्हि दुर्गाशरणरथ महोदयानां वैदिकमङ्गलवाक्यानन्तरमेव वयं कार्यक्रमम् अग्रे सारयामः। इदानीम् अहम् अनुरुन्धे आचार्यः दुर्गाशरणरथ महोदय वैदिकमङ्गलवाक्येन एकाधिक एकशततम व्याख्यानस्य प्रारम्भं कुर्वन्तु। दुर्गाशरणरथ महोदय। श्री गुरुभ्यो नमः। हरिः ओम्। वाजिनां वाजो वतुहक्षो अस्मान् रेतस्सिक्तममृतं बलाय विश्वे देवा अभियत्सं बभूवुस्तनमाधिनोतु परजयाधनेन वाज्यहं वाजिनस्योपहूत उपहूतस्य हक्षयामि वाजे वाजीभूयासं सवितरा प्रसूता दैव्याप उन्दन्तु ते तनुम् दीर्घायत्वा यवर्चसे येन धाता बृहस्पतिरिन्द्रस्य चायुषेवापत तेन ते वपामि ब्रह्मणा जीवात वे जीवनाय दीर्घायत्वा यवलाः यवर्चसे सुप्रजास्त्वाय चासा अथो जीवः शरदः शतम्। हरिः ओम्। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अयिमान्यः महर्षि वेदव्यास प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः अर्वाचीन साहित्य गवेषणा धारा इति कार्यक्रमस्य सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयाः वाग्मिनः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः बहूनां विश्वविद्यालयानां कुलपतिचराः भारतमातुः योग्यपुत्रेषु अन्यतमाः आचार्याः हरिकृष्ण सत्पथि महोदयाः जेषाम् आशीर्वादेन अयं कार्यक्रमः प्रचलति, जेषाम् अनुप्रेरणया वयं सर्वे अग्रे गच्छामः, ते भवन्ति अस्माकं प्रातनमस्याः आचार्याः हरिकृष्ण सत्पथि महोदयाः। कार्यक्रमस्य प्रारम्भे अहं तेषां चरणकमलयोः नतिततिः विनिवेदयामि। यथा भवन्तः सर्वे जानन्ति, अस्माभिः सह ये संयोजिताः सन्ति अपरे अस्माकं आचार्याः गुरवः, ते भवन्ति साक्षात् सरस्वती स्वरूपाः साहित्यशास्त्रेषु कृतभरी परिश्रमाः श्री जगन्नाथ संस्कृत विश्वविद्यालयात् लब्धवसराः आचार्याः प्रमोद चंद्र मिश्र महोदयाः, येषां काचित् विशिष्टा शैली वर्तते। भवन्तः सर्वे रविवासरं श्रुतवन्तः। ते साक्षादेव श्लोकान् विरचित्य अत्र उपस्थितेभ्यः सर्वेभ्यः आनुष्ठानिकरूपेण स्वागतं कुर्वन्ति। अतः कार्यक्रमस्य प्रारम्भे तेषां चरणकमलयोः अपि अहं साधुवादं कृतज्ञतां प्रणतिततिः विनिवेदयामि। भवन्तः सर्वे जानन्ति, अस्माकं समन्वयकाः ये भवन्ति छात्रवत्सलाः, छात्राणां कृते दत्तप्राणाः, ते प्रति रविवासरं नूतनं कार्यक्रमम् आनीय उपस्थिताः भवन्ति। भारतवर्षे के कुत्र कस्मिन् विषये कार्यं कुर्वन्ति, अस्मिन् विषये ते सदैव यतमानाः सन्ति। यथा छात्राः नूतन विषयं ज्ञातुं शक्याः भवेयुः इति हेतोः ते अपि अस्माकं समेषां धन्यवादार्हाः पूजनीयाः। अस्माकं समन्वयकाः आचार्याः बुद्धेश्वर षडङ्गी महोदयाः, ते भवन्ति आशु कवयः। भवन्तः प्रति प्रातः भवन्तः अस्माकं ग्रुप् मध्ये पश्यन्ति, तत्र ते अपि प्रतिदिवसं नूतनं श्लोकं तत्र रचयित्वा अस्माकं कृते प्रेषयन्ति।
इति हेतोः तेषामपि अत्र कार्यक्रमस्य प्रारम्भे अहम् अभिवन्दनं करोमि। महदिदं सौभाग्यम् अद्य ये अस्माकम् आमन्त्रणं स्वीकृत्य अस्माभिः सह संयोजिताः सन्ति ते भवन्ति उत्तराखण्ड प्रदेशतः। तत्र DAV PG कॉलेज डेहराडून इत्यस्य संस्कृत विभागस्य आचार्याः डॉक्टर प्रोफेसर राम विनय सिंह महोदयः, जेषां जे भवन्ति न केवलं तत्र संस्कृत साहित्ये संस्कृतातिरिक्तं विभिन्नासु भाषासु तेषाम् अबाधा गति वर्तते। यथा अत्र अहं पश्यामि तेषां मौलिक पुस्तकानि 11 संख्यकानि पुस्तकानि इदानीं यावत् प्रकाशितानि सन्ति। तत्र अप्रकाशितानि सन्ति, साक्षादेव प्रकाशं प्राप्स्यन्ति 4 पुस्तकानि। पुनश्च अनुदित पुस्तकरूपेण तेषां ग्रन्थद्वयं वर्तते, सम्पादित ग्रन्थद्वयम् अपि वर्तते। ते षट् पत्रिकाणाम् अपि सम्पादकाः भवन्ति। महदिदं सौभाग्यम् अस्माकम् आमन्त्रणं स्वीकृत्य ते अद्य अत्र अस्माभिः सह संयोजिताः सन्ति। अद्य तेषां विषयः वर्तते पंडित जानकी वल्लभ शास्त्रीकृत काव्येषु गवेषणाधारा इति हेतोः व्यासश्री परिवार पक्षतः अहं तेषाम् अभिवन्दनं करोमि, स्वागतं करोमि। तेषां मौलिक कृतिषु यथा शाश्वती भवति संस्कृत गीतमालिका, मुक्ता सती संस्कृत मुक्तकम काव्यम तत्र 2010 मध्ये प्रकाशितमस्ति। सेबधी वर्तते अर्वाचीन संस्कृत साहित्यकाराणां परिचयात्मकः ग्रन्थः। वैचारिकी अपरः ग्रन्थः, जस्तु शोधात्मक आलेख्यः तत्र वर्तते। तत्र स्वरंभरा भवति हिंदी गीत सम्बलितं पुस्तकं। हिमालय से उद्घोष 2013 मध्ये तत्र प्रकाशितं वर्तते। तत्र राष्ट्रीयता एवं राष्ट्रवाद एवं प्रकारेण मूल्यांकन एवं पुनर्मूल्यांकन एवं प्रकारेण एकं पुस्तकमपि तेषां प्रकाशितं वर्तते। प्राभातिक शतकं संस्कृत मुक्तक काव्यं तेषामपि प्रकाशितमस्ति। द्रौणी भवति एकं खण्डकाव्यं तेषाम् इदानीं प्रकाशनाधीनं वर्तते। समीक्षण इदानीमपि प्रकाशाधीनं वर्तते इदं पुस्तकम्। एतद् अतिरिक्तं मौलिक तत्र कृतयः इदानीं प्रकाशनम् अपक्ष्यन्ते। इदानीं रोशनिकपृष्ठ प्रणय पथिक खण्डकाव्यं, रोशनिक पृष्ठ भवति गज्जल काव्यं, धनाक्षरी काव्यं, धातु महार्णव धातुकोश तत्र 10 खण्डानि तत्र वर्तन्ते। अत्र 10,000 पृष्ठात्मकम् इदं पुस्तकं भवेत्। अनुदित ग्रन्थेषु प्रतीक्षा खण्डकाव्यं, जति तमिश्रा प्रकाशनाधीनं वर्तते इदं इदानीं। सम्पादित ग्रन्थेषु शैवी पूर्णमदः पूर्णमिदं। सम्पादित पत्रिकासु भवति जिज्ञासा, उद्गाता, गुंजन, हिमालय जयराम संदेश एवं प्रकारेण तेषां बहवः ग्रन्थाः तत्र प्रकाशिताः सन्ति। बहूनि पुस्तकानि अप्रकाशितानि सन्ति। पुनश्च भविष्यति काले तेषां प्रकाशनं भविष्यति। एतद् अतिरिक्तं तेषां विभिन्नासु चर्चागोष्ठीषु पाण्डित्यं दरीदृश्यते। इति हेतोः महत् सौभाग्यम् अस्माकं व्यासश्री परिवार पक्षतः अहं प्रोफेसर राम विनय सिंह महोदयानाम् अत्र स्वागतं विदधामि। मन्ये अस्माकं छात्राणाम् अवश्यमेव उपकारः भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। इति हेतोः व्यासश्री परिवार पक्षतः पुनः एकवारं तेषां कृते साधुवादं विनिवेदयामि। अत्र कार्यक्रमस्य प्रारम्भे
कार्यक्रमे यथा कोऽपि बाधः न स्यात् तदर्थं ये शृङ्गेरी प्रदेशतः अस्माकं मङ्गलाचरणं कृतवन्तः ते भवन्ति अस्माकं कनिष्ठ भ्रातृकल्पाः दुर्गाचरणरथमहोदयाः ते अपि स्वागतार्हाः। अत्र उपस्थिताः सर्वे शोध छात्राः मार्गप्रदर्शकाः समेषां कृते अहम् अत्र स्वागतं करोमि। आनुष्ठानिकरूपेण इदानीं स्वागतं करिष्यन्ति अस्माकम् आचार्याः कविकोकिलाः कवितल्लजाः साहित्यशास्त्रेषु कृतभूरिपरिश्रमाः अलङ्कारशास्त्रेषु येषाम् अबाधा गति तलस्पर्शी गतिः वर्तते ते भवन्ति अस्माकं प्रमोदचन्द्रमिश्र महोदयाः। इदानीं महोदयाः अनुरोध्यन्ते भवन्तः आनुष्ठानिकरूपेण अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं कुर्वन्ति इति। आचार्यः। तत्र प्रबला वृष्टिः अस्ति एतदर्थम् अहं तु इदानीम् अस्माकं सविधे अन्येपि कवयः सन्ति वरिष्ठाः कवयः अस्माकं मित्रमणयः अरविन्द तिवारी महोदयः। अद्य तु तेषां कृते अस्माकं प्रार्थना भवतु त एव आचार्याणां समेषाम् एव स्वागतं कुर्वन्तु। अरविन्द तिवारी महोदय। अस्तु अस्तु। अस्माकं मित्रमणयः सारस्वत प्रतिभावन्तः कारयत्री भावित्री प्रतिभायुक्तः स एव अद्य स्वागतभाषणम् उपस्थापयन्ति। एकैश्वर्ये स्थितोऽपि प्रणतबहुफले यः स्वयं कृत्तिवासाः कान्तासम्मिश्रदेहोऽप्यविषय मनसाम् यः परस्तादयतीनाम् अष्टाभिर्यस्य कृष्णं जगदपि तनोभिर्बिभ्रतो नाभिमानः सन्मार्गालोकनाय व्यपनयतु सबस्तामसीं वृत्तिमीशः। सम्माननीयाः व्यासश्री परिवारस्य अस्माकम् अध्यक्ष महोदयाः, अद्य ये विशिष्ट वक्तारः सन्ति अस्माकम् अग्रजवर्याः विश्रुताः सुकवयः प्रोफेसर रामविनय सिंह महोदयाः। महोदय इति कथनेन अस्माकं पारिवारिकी सम्बन्धविच्छेदः प्रतीयते, अतः अहं सम्बोधनेन भैया अग्रज एव भाषे सर्वथा, किन्तु औपचारिकतया अत्र एतेषां विषये किं वदेयम् अस्माकम् आचार्यैः परिचयपुरस्सरं सर्वमपि निवेदितमेव प्रशांत कुमार महला महोदयैः, किन्तु अहम् एतदेव कथयितुं शक्नोमि यत् दुर्लभा एतादृशाः विरलाः एव आचार्याः भवन्ति ये जीवनं संस्कृतिमयं स्वकीयं निर्माय अन्यानपि समुपदिशन्ति। उत्तरप्रदेशात् सर्वमपि शिक्षादिकं सम्प्राप्य उत्तराखण्डे देवनगरे तत्रापि हिमालयो नाम नगाधिराजः कदाचित् अहमपि आतपक्लान्तः तत्र शैत्यं लब्धुं गच्छामि देहरादूनं प्रति। हार्दिकं भवतां स्वागतम् अभिनन्दनं करोमि। लालायिताः उत्कण्ठिताः श्रोतारः इदानीं भवतः श्रोतुं तान् अहं कदापि प्रतीक्षारतान् कर्तुं नैव समुत्सुकोऽस्मि। अतः पौनः पुण्येन अस्मिन् कार्यक्रमे ये केचनपि अस्माकम् अतिथयः श्रोतारः बन्धवः अस्माकं प्रियः डॉक्टर विमलेन्दु कुमार त्रिपाठी अनेनैव प्रकारेण अनेके श्रोतारः सन्ति। केषां नामानि ग्राह्यानि। ये अत्र उपस्थिताः दूरस्थाः सन्ति, कदाचित् यूट्यूब फेसबुक द्वारा अपि अस्माकं कार्यक्रमाणां प्रसारणं भवति, भावी काले भविष्यति। तत्र ये द्रष्टारः श्रोतारः भविष्यन्ति तेषां सर्वेषां कृते अद्यैव अभिनन्दनानि स्वागतवचांसि मया अस्मिन् कार्यक्रमे प्रदीयन्ते। भवन्तः सादरम् एतेषां महानुभावानां प्रोफेसर रामविनय सिंह महोदयानां वचांसि शृण्वन्तु इत्येवम् उक्त्वा पुनरेकदा सर्वेषां समुपस्थितानां स्वागतं कुर्वाणः बुद्धीश्वर सारंगी महोदयस्य आदेशं पालयन् अहं विरमामि। ओम नमो नमः। अस्तु, अरविन्द महोदयाः अस्माकं
झटित्येव आमन्त्रणं स्वीकृत्य अत्र उपस्थितेभ्यः सर्वेभ्यः आनुष्ठानिकरूपेण भवन्तः स्वागतं कृतवन्तः इति हेतोः भवन्तः अपि धन्यवादार्हः स्वागतयोग्याः। अहं व्यासश्रीपरिवारपक्षतः भवतामपि साधुवादं विनिवेदयामि। मन्ये इदानीम् अस्माकं सभापतयः अस्माभिः सह संयोजिताः न सन्ति कार्यवशात्, तर्हि वयं साक्षात् विषयप्रवेशं कुर्मः। यदा अस्माकं सभापतयः आगमिष्यन्ति पुनः तेषाम् आशीर्वचनं वयं स्वीकुर्मः। इदानीम् अहम् अनुरुन्धे अस्माकम् आचार्यान् रामविनयसिंह महोदयान् ते कृपया भवन्तः भवतां विषयम् उपस्थापयन्तु इति। आचार्य। धन्यवादाः। प्राची संध्या काचिदन्तर्निशाया प्रज्ञादृष्टे रञ्जन श्रीरपूर्वा वक्त्रे वाणी भातु मे वाजिवक्त्रा वागीशाख्या वासुदेवस्य मूर्तिः प्रणताज्ञानसन्दोहध्वान्तध्वंसन हेतवे नमामि तुरगग्रीवम् हरिं सारस्वतप्रदम् हरिं सारस्वतप्रदम्। सम्मान्याः सभाध्यक्ष महोदयाः, सुकवयः आचार्य हरे राम हरे कृष्ण शतपथी महाभागाः, प्रास्तावकाः आचार्य प्रमोद चंद्र मिश्र महाभागाः ये इदानीं समुपलब्धाः न सन्ति। संयोजकाः आचार्य प्रशांत कुमार महला महाभागाः, समन्वयकाः डॉक्टर बुद्धेश्वर षडंगी महाभागाः, स्वागतकर्तारः मेनुजवर्याः आदरार्थे बहुवचनम् कर्तव्यम् इति मत्वा डॉक्टर अरविंद तिवारी महाभागाः, प्रेष्ठाः डॉक्टर बिमलेन्दु त्रिपाठी महोदयाः, अन्येपि सर्वे समुपस्थिताः पटलस्थिताः विद्वांसः समेषां कृते नमांसि भूयांसि। महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र द्वारा समायोजितेस्मिन् सर्वे विद्वांसः ये अत्र समुपस्थिताः सन्ति तेषां कृते हृदयतलादेव धन्यवादाः। अद्य आचार्य जानकी वल्लभ शास्त्री कृत काव्य कृतिषु गवेषणाधारा इति विषयम् अधिकृत्य इदानीं वक्तव्यं वर्तते। अतः विषयमेव अधिकृत्य इदानीं वच्मि। प्रदाय सम्मानमीदृशं प्रसादमासादितवन्तश्चेत् भवन्तो न तर्हि तद् विषये किमपि कथयितुं कामये। न हि अहं तादृग्गहं भाव प्रभावितो यत् स्वं परस्वं वा न स्वीकर्तुं शक्नुयाम्। अतः सौभाग्यात् समवाप्तं भवत् सेवावसरं सानन्दमभिनन्दनेन मंद मंदं वा विनिवेदयामि किंचित् आचार्य जानकी वल्लभ शास्त्री विषये, एतेषां कृति विषये, एतेषां व्यक्तित्व विषये। मान्याः, गोविंदो गोनविन्दः कविरकविरसौ नीलकण्ठोपकण्ठः। गोविंदो गोनविन्दः कविरकविरसौ नीलकण्ठोपकण्ठः। क्षेमो न क्षेम पक्षः गलितमदभरः फल्गुबन्धः सुबन्धुः। सत्काव्योल्लास लीला कलित कलकले काकली कोकिलेस्मिन्। सत्काव्योल्लास लीला कलित कलकले काकली कोकिलेस्मिन्। द्राक्षा माधुर्य दीक्षा क्षममपि गणये पंडितं पंडमेव। द्राक्षा माधुर्य दीक्षा क्षममपि गणये पंडितं पंडमेव। स्वकीये चंचन नवे यौवने विद्यार्थी जीवने एव गुरुचरणानां कवितार्किक चक्रवर्तीनां महादेव शास्त्री महाभागानां एतादृग्भिः शाश्वत शुभाशीर्वचोभिः अभिषिक्ताः मान्यमान्याः वदान्याः महाकवयः आचार्य जानकी वल्लभ शास्त्रिणः अर्वाचीन संस्कृत कवि शरणौ अग्रेसराः इव विलसन्ति। नात्र कापि विप्रतिपत्तिः विदुषाम्।
संस्कृत नवगीत परंपरायाः जनक भूतानाम् आचार्य जानकी वल्लभ शास्त्री पादानां लोकावतरणं नूनमेव संस्कृत साहित्यस्य कृते एका विलक्षणा घटना एव इत्यहं मन्ये। एतेषां कविमूर्धन्यानां प्रज्ञापूता लेखनी सर्वथा अभिनव लेखनाय कृत संकल्पा विलोक्यते। पिष्टपेषण पद्धतिं परिहाय किंचिन नूतनमेव लेख्यमिद्धिया कवन्ते कविवरा इमे। वाग्देवीं सरस्वतीं समर्चयन्तो मृदु मसृण पदशय्या संपृक्ताभिः गीतिकाभिः। काकली नाम्नि स्वकीये प्रथमे गीतिकाव्ये भारती वसंत गीतिरित्याख्ये प्रथम एव गीते निनादय नवीनामये वाणी वीणां मृदुं गाय गीतिं ललित नीतिलीनां। मधुर मंजरी पिंजरी भूतमाला वसंते लसंतीह सरसा रसाला। कलापा सकल कोकिला काकलीनां निनादय नवीनामये वाणी वीणाम् इत्यादिभिः भावभर पंक्तिभिः वसंत देवीं समर्च्य कविवरेण्याः स्वयमेव काव्य संसारे प्रत्यग्र संधान कौशलं संकेतयन्तीति नात्र विदुषां विमतिः। भवन्तः सर्वे जानन्ति वा यथा हिंदी साहित्ये वरदे वीणा वादिनी वरदे इति नामकं गीतं प्रसिद्धं वर्तते सरस्वती वंदना रूपे, तथैव संस्कृत वाङ्मयेऽपि निनादय नवीनामये वाणी वीणाम् इति नाम्नी गीतिः प्रसिद्धा एव वर्तते सरस्वती वंदना रूपे। संस्कृत साहित्यस्य सुदीर्घ परंपरा वाहिनीं भूमिं संस्कृष्य संसिच्य च किमप्यभिनवमेव समुत्पादयितुं प्रयत्नाः सुकवयः जानकी वल्लभ शास्त्रिणः संस्कृत काव्यकाराणां हृदि वृथा बद्ध वृद्ध ऊर्जिमेव हेतुमीहन्ते भृशम्। अतएव काकली व्याजेन व्यंजना वृत्त्या निगदन्ति। तावत् कोकिल ललितां नवरस वलितां च काकलीं कलय। तावत् कोकिल ललितां नवरस वलितां च काकलीं कलय। यावत् प्रावृषिभेको नवदत्येको विभूमिसेक संभ्रान्तः। एतादृशानाम् अलौकिक प्रतिभा प्रवेक प्रबलितानां शास्त्रीपादानां व्यक्तित्व विषयेऽपि किंचिन् नूनमेव ज्ञातव्यमिद्धिया वच्मि तावत् कविकुल जीवन वृत्तमिदानीं संक्षेपेण। बन्धवः, आचार्य जानकी वल्लभ शास्त्री महाभागानां पूर्व पुरुषाः श्री सिद्धेश्वर पाठक महोदयाः बिहार प्रान्तस्य हजारीबाग जनपदस्य अमरुत क्वचित् आरुत इत्यपि उपलभ्यते। अमरुत इति ग्रामात् समागत्य साम्प्रतिक गया जनपदस्य मैगरा नामके ग्रामे निवासं चकार। तदानीं ते प्रतिष्ठापितैः कायस्थैः साकं धर्मादि कार्य सिद्ध्यर्थं समागतवन्तः। तेषामेव शाकद्वीपीय ब्राह्मण कुलोत्पन्नानां धर्मपरायण विद्योपासना निरतानां विदुषां परंपरायाम् एकादश वंश श्रृंखलायां जानकी वल्लभ शास्त्रिणो भूवन्। वैक्रमाब्दस्य 1973 तमे वर्षे माघ मासस्य शुक्ले पक्षे द्वितीयायां तिथौ बुधवासरे बुध शिरोमणय इमे। आंग्ल दिनांकानुसारेण 5 फरवरी 1916 तमे वर्षे एतेषां जन्म अभवत्। एतेषां मातुः नाम अनुपमा आसीत्। पितुर्नाम चासीत् रामानुग्रह शर्मा। लघ्वी काशीवासीत्। तदानीं सः मैगरा ग्रामः। नैके विद्वांसस्तत्र साधना निरताः निवसन्ति स्म। तत्रैव धर्मकुल गौरव मगूरयन् बालमिहिर इव अयं जानकी वल्लभ नामा शिशुः लोक तिमिरमपहर्तुमेव जनिं चकार। बाल्ये लाल्यमुपेक्ष्य स्वर्गं गतायां मातरि बाल सूर्यभूतोऽयं शिशुः विपश्चित पश्चिमानां पितृचरणानां सान्निध्यमवाप्य प्रारंभिकीं शिक्षां समधिगतवान्। 1927 ईस्वीये वर्षे मैगरास्थ शारदा संस्कृत विद्यालयात् प्रथमा परीक्षां प्रथम श्रेण्याम् उत्तीर्णवान्। तदनु 1929 तमे वर्षे साहित्य व्याकरणयोः मध्यमा परीक्षामपि प्रथम श्रेण्यामेव गोविंद संस्कृत विद्यालयात् उत्तीर्णवान्। ततः 1932 तमे वर्षे
शास्त्री परीक्षायां 1934 तमे वर्षे बिहारोत्कल प्रान्तयोः आचार्य परीक्षायां च सर्वप्रथमं स्थानं लेभे। तदनन्तरं काश्यां काशी हिंदू विश्वविद्यालये चाधीय स्वर्ण पदकेन साहित्य रत्न परीक्षामुदतरत्। अनन्तरं 1936 तः 1938 वर्षं यावत् मध्य प्रदेशस्य रायगढ़ राज्ये महाराज चक्रधर सिंह महोदयस्य राजकवि पदम् कृतवान्। पुनस्तमपि विहाय 18 जुलाई 1939 तमे वर्षे बिहार प्रान्तस्य मुजफ्फरपुर नगरम् अधिगतवान्। तत एव संस्कृत महाविद्यालयात् वेदान्ताचार्य परीक्षामुत्तरत्। 1944 तः 1952 वर्षं यावत् धर्म समाज संस्कृत महाविद्यालये मुजफ्फरपुर एव अयमाचार्य जानकी वल्लभ शास्त्री महोदयः साहित्य विभागस्य अध्यापको भूत्वा 1953 तमे वर्षे तत्रैव रामदयालु सिंह महाविद्यालये प्रवक्तृपदम् कृतवान्। ततः 1978 तमे वर्षे सेवानिवृत्तो भूत्वा 1978 तः 1980 वर्षं यावत् पटना विश्वविद्यालये अतिथि प्राध्यापक रूपेण पाठितवान्। संक्षिप्ततया एतदेवास्ति शैक्षिकं वृत्तं कविवर्यस्य जानकी वल्लभस्य। किन्तु इतोप्यधिकं विज्ञापनीयम् एतेषां कविमूर्धन्यानां जीवनवृत्त विषये, यतो हि एतेषां जीवनवृत्तं स्वयमेव गद्यपद्यात्मकं काव्यभूतमेव। कवेः काव्यं स्वयं कविः इति प्रसिद्धिः वर्ततेव। सहृदयाः जानन्तु तावत् प्रथमं मातृपितृचरणानां विषये किञ्चित्। कविवराणां जानकी वल्लभ शास्त्री वर्याणां माता न केवलं नाम्नैव प्रत्युत व्यवहार दृशापि सर्वथा अनुपमा एव आसीत्। स्वयमेव एकस्मिन् हिंदी संस्मरणे लिखन्ति कविवराः, मेरी माँ का नाम अनुपमा था। गेहुआ रंग, मझोला कद, चौड़ा मुंह, मुंह पर शीतला के 2-4 चिन्ह, शरीर पर अति साधारण वस्त्र और अल्प मूल्य 2-1 आभूषण, प्रसन्न प्रकृति, निश्चल बोल, यह मेरी माँ थी। एके नान्येन गया वास्तव्येन विदुषा श्री लाल बिहारी मिश्र महाभागेनापि व्यलेखि स्वकीये हिंदी ग्रंथे अनुपमा देव्याः वैशिष्ट्याख्यानि। अपने एकमात्र पुत्र की रक्षा के लिए इनकी माँ स्वधर्मनिष्ठ देवी देवताओं की पूजा अर्चा तो किया ही करती थी, मुसलमान फकीरों की मजारों पर भी सजदे करवाती थी। वह इतनी साध्वी थी कि हिंदू मुसलमान दोनों उनसे प्रसन्न रहते थे। कहा जाता है कि इतनी लोकप्रियता उस गांव में किसी कुलवधू को न कभी पहले प्राप्त हुई थी न बाद में प्राप्त हुई। दुर्भाग्यवशात असमय एव मातुः अनुपमायाः गोलोक गमनं जातम्। तदानीं चतुर्वर्ष देशीय एव आसीदयं कविः। एतादृशी वेदना कस्यापि मातृविरहित जनस्य मानसं भृशं मथनात्येव। कवेरपि दशा तादृशी एव चित्तविदारिणी आसीत्। जानकी वल्लभ महाभागानां काकली नाम्नि पुस्तके समर्पण प्रसंगे वेदनोपहत चित्तानां प्रसृता भावाभिव्यंजना केषां न सचेतसां हृदयानि तरलीकुर्वन्ति, केषां न भावुकानां नेत्रे सजलयन्ति। अम्ब प्रतिबिम्बमपि न दर्शयसि, बाल्ये लाल्यमुपेक्ष्य मां त्वनुगतासि, किमपराधं मयापराधं वा क्षमस्व। तदा कुपुत्रो जायेत क्वचिदपि कुमाता न भवति। हन्त रुदन्तं विहाय शिशुं मां प्रस्थितायां दिवि, त्वयि तातेनाहं त्वन्निर्विशेषं पोषितः सुष्ठु। परिपुष्टोऽस्मि अतः शृणु कामपि काकलीमविकलां, श्रुति सुखदां दूरादेव मातर्नाथ परं किंचित्। यद्यपि पक्षपातं विहाय प्रसरति सेयं, परं पश्य कुहु ध्वनेः प्रभावमम्ब। शुक्ल पक्षेऽपि कृष्ण पक्षो जायते, चित्रममित्र मुख मृगांक मंडले।
विदग्ध विहंगमा अपि केनापि न शिक्षिताम शिशोर्मे सदोषाम भणितिम कथमा कर्णयिष्यन्ति सगन्धाः किंतु त्वं तु श्रोष्यस्येव परपुष्टस्यापि स्वशिशोः निर्वचन परीक्षा क्षममपि व्याहृति माकर्ण्य का नाम न जननी लोकोत्तरानंद मनुविंदति लोकोत्तरे। एवं जानकी वल्लभ शास्त्री महाभागानां पितृचरणाः पंडित रामानुग्रह शर्मणोपि विद्या विद्योतितान्तःकरणाः पदवाक्य प्रमाणज्ञाः आसन्। सर्वतंत्र स्वतंत्रैः पंडित अंबिकादत्त व्यास महाभागैः निरीक्षिताः शिवस्वरूपैः काशीस्थैः विद्वन्मूर्धन्यैः महामहोपाध्यायैः पंडित शिवकुमार शास्त्री महाभागैः परीक्षिताः इमे पंडित प्रवराः स्वयमेव स्वपुत्रं जानकी वल्लभं पाठयित्वा जिह्वाग्रे वाग्बीजं च विरोप्य नारिकेल फल संमितं व्यवहारं प्रदर्शयन्तः वैदुष्य मंडितं लोकपूज्यं कविं निर्मितवन्तः इत्यस्माकं महत् सौभाग्यमेव। सर्वं जयमन्विच्छेत पुत्रादिच्छेत पराजयमिति वचनमधिगम्य क्रूरतयापि स्वपुत्रं भूयो अदण्डयन्निति स्वयमेव पुत्रत्वेन कविः जानकी वल्लभो व्यनक्ति स्वकीये पितृदेव इत्याख्ये संस्मरणे राष्ट्रवाण्यः। गोमुख व्याघ्र के विपरीत पिताजी मेरे लिए सब दिन व्याघ्र मुख गौ रहे हैं। नारियल की तरह उनका ऊपरी छिलका बड़ा कड़ा है। अवश्य ही मुझे सुस्वादु गिरी भी चखने का सौभाग्य प्राप्त होता रहा, परंतु यह बात भी कभी भूलने की नहीं है कि ऊपरी छिलके छिलते समय बार बार हथेली लहूलुहान होती रही है। उन्होंने मुझे इतनी बार पीटा है, इतना पीटा है और इतनी निर्दयता से पीटा है कि वह अधिक से अधिक मेरे लिए मान्य और श्रद्धेय ही बने रह गए हैं। लाख लाख चेष्टाओं के बाद भी मैं उन्हें प्राणों का प्यार न अर्पित कर सका। उनका उद्देश्य अति पवित्र एवं महान था, किंतु मेरे दुर्भाग्य से उसका साधन उन्होंने क्रूर और कुत्सित पसंद किया था। एकोपरः प्रसंगोपि वैशिष्ट्य पूरित एव पंडित प्रवराणां रामानुग्रह शर्म महाभागानां 16 वर्ष देशीयः पुत्रः जानकी वल्लभः अध्ययनार्थं यदा वाराणस्यां काशी हिंदू विश्वविद्यालयं गतवान् तदानीमेव अध्ययन काले एकदा अस्वस्थोऽभवत्। चिकित्सालयादेव सूचनार्थं स्वपितरं प्रति पत्रं प्रेषितवान्। तस्मिन् पत्रे एकस्मिन् स्थाने वाक्यमेकं लिखितमासीत्। किमपराधं मया जात्वपि न स्म्रियेयत्। किमपराधं मया जात्वपि न स्म्रियेयत्। अनवधानतावशात् लिखितं स्म्रिये इति पदं पठित्वा पितृपादानां यदुत्तरमागतं तत् पुनस्तेषां वात्सल्यस्य तदेव विलक्षणमेव स्वरूपं व्यनक्ति यस्य वर्णनं पूर्वं कृतम्। स्मारं स्मारं वाग् ब्रह्म विस्मृतिन्ते दावानल ज्वालाकुले महारण्ये मो मुह्यते मन्मनः केन पुनः स्मरिष्यसे। दावानल ज्वालाकुले महारण्ये वाग् ब्रह्म विस्मृतिन्ते मो मुह्यते मन्मनः केन पुनः स्मरिष्यसे। किंतु बंधवः जानकी वल्लभ शास्त्री महाभागाः आजीवनं स्वपितृपादानां सेवार्चने दत्तचित्ताः आसन्। पितरि दिवंगते सति तेषां स्मृतौ स्वगृहे श्वासन सम्मुखमेव पितृमन्दिरं संस्थाप्य नित्यं पूजनं कुर्वन्ति स्म। न केवलम् एतत् सर्वं श्रुतं प्रस्तूयते मया, प्रत्युत सर्वं मयावलोकितं प्रत्यक्षमेव। स्वयमेव संस्मरणे शास्त्री वर्याः लिखन्ति श्रद्धा विनिवेदन पूर्वकम। वह मेरे पिता ही नहीं, माता और पिता, बंधु और गुरु सब कुछ है। केवल सखा के स्थान पर मैं गुरु पद का प्रयोग करता हूँ। गुरु त्वमेव
कहना समुचित समझता हूं। काकली नाम के गीत संकलने भी तातम प्रति मनोगतम समभिव्यंजयन कोपि एकोनविंश वर्ष देशीयः पुत्रः कविः किम रचयति इत्यपि नूनमेव अवलोकनीयम्। तात कथम कथयेयं साम्प्रतमस्ति न मे हृदये ह्रीः। तात कथम कथयेयं साम्प्रतमस्ति न मे हृदये ह्रीः। पुरः श्रीमतो यतोऽर्पितेयं मया विकच शिशुता श्रीः। देव सेवया समधिगतं यद् वागर्थाभिज्ञानं तत्फल स्वरूपं मे प्रसृतं हरति काकली गानम्। तत्त्वमस्ति किंचिन्न पदानां क्रीडनमेतत् कृपया। तत्त्वमस्ति किंचिन्न पदानां क्रीडनमेतत् कृपया। श्रोतव्यं तु तथाप्यगायि यत् प्रथमं बालेन मया। यत् प्रथमं मया बालेन अगायि तत् श्रोतव्यं वर्तते इति कथयति। एकः पुत्रः स्वपितरं प्रति मान्याः सहृदयाः आचार्य जानकी वल्लभ शास्त्री वर्याणां रचनासु गेयता लय प्रवाहः जयदेवादीनामिव सरस मधुर कोमल कांत पदावली प्रयोगाः हिंदी काव्य धारायाश्छायावादस्य स्वच्छंदतावादस्य च विच्छत्तिरस्ति। भूयांसः अनन्य सामान्य गुणाः स्फुरन्ति। संस्कृत हिंदी उर्दू आंग्ल फारसी प्राकृत बांग्लादेशु बहवीषु भाषासु विलक्षणा गतिरस्ति एतेषां कविधौरेयाणाम्। संस्कृत भाषायां कविवरेण्यानां पंचकृतयः सन्ति साम्प्रतं समुपलब्धाः। काकली, बंदी मंदिरम, लीला पद्मम, प्राच्य साहित्यम, सा इति नामानि सन्ति। इदानीं पूर्णरूपेण काकली एव समुपलब्धा वर्तते। अन्ये ग्रन्थाः पूर्णतः नोपलभ्यन्ते। तथापि इतस्ततः प्रकीर्णानि भूयांसि पद्यानि मया संकलितानि। आचार्य जानकी वल्लभ शास्त्री का संस्कृत कवित्व इत्याख्ये मदीये पुस्तके तानि प्रकीर्णान्यपि पद्यानि परिशिष्ट भागे सादरं संकलितानि सन्ति। इदमेव पुस्तकं वर्तते मदीयम् आचार्य जानकी वल्लभ शास्त्री का संस्कृत कवित्व। आचार्य वर्याणां व्यक्तित्व कृतित्व विषये इदं पुस्तकं मया व्यरचि। एतदस्ति मदीयं पुस्तकं जानकी वल्लभ शास्त्री विषये लिखितं वर्तते। एतेषां काकली कोकिलानां कवन कौशलं दर्शं दर्शं मोमुद्यन्ते न केषां सचेतसां चेतांसि। संस्कृत नवगीत परंपरायाः सूत्रधार भूताः सन्ति जानकी वल्लभ शास्त्रिणः एव। एतेषां गीतेषु अलंकाराणां झंकृतिः, भावानां सान्द्रत्वं, रागाणां सप्राणत्वं, करुणायाः नैजं कलकलत्वं च पदे पदे परिस्फुरन्ति। श्रीमन्तः केदारनाथ शर्मा सारस्वत महाभागाः निगदन्ति काकली कोकिलानां कलकलं श्रावं श्रावम्। एतेषां काकली शब्दतश्च अर्थतश्च वर्णनीय विषय वैशिष्ट्येन रचना नैपुण्येन नावीन्येन च संस्कृत साहित्य संसारे कामपि जागरां जनयेत् समाहरेच्च सहृदय हृदयानीति सुदृढोऽस्माकं विश्वासः। कवेरस्य प्रसन्न मधुरां ललित ललितां रमणीय कमनीयां शब्दावलीं रचना कौशलं विन्यास वैभवं सर्वमपि प्रौढ़तरमालोक्य सुदृढ़ं वक्तुं पारयामो यदयं कविः संस्कृत शब्द भाण्डागारे तत्तत् काव्य मर्मस्वपि पूर्णमधिकारं प्रावीण्यं च स्थापयति प्रौढिमुद्गतो विद्वांश्च। तदानीन्तनीयाः विहारोत्कल संस्कृत शिक्षाध्यक्षाः श्रीमन्तः ईश्वरी दत्त दौर्गादत्ति महाभागाः 1935 तमे वर्षे जानकी वल्लभ शास्त्री कवेः काकलीमधिकृत्य लिखितवन्तः विमुग्ध भावैः। किं लिखितं शृण्वन्तु तावत् भवन्तः। जानकी वल्लभ कवे शिक्षा द्राक्षार्द्र माधुरी। जानकी वल्लभ कवे शिक्षा द्राक्षार्द्र माधुरी प्रतिमा प्रतिमाया वा प्रतिभायाः प्रतिष्ठिता। तन्मनस्तनयत्नोरवा त्यानास्तनित संततिः तत्साधुता समुद्रेक सुधा दीधिति दीधितिः। तत्साधुता
समुद्रेक सुधा दीधिति दीधिति साहिती सरसी तीर्थ स्नान पुण्य पुरस्कृति सदादर सदाचार मंदार मृदु मंजरी सचेत चातक व्रातानंद संदोह कंदली कर्तृकर्मण्यता कीर्ते सौवर्णी वा पताकिका कर्तृकर्मण्यता कीर्ते सौवर्णी वा पताकिका कांता कांतिमती काम्या कवि कोकिल काकली कांता कांतिमती काम्या कवि कोकिल काकली करोतु काकली नित्यम कोविदानां कुतूहलम्। एवमेव आचार्य शास्त्री वर्याणां विलक्षणं कवित्वं विलोक्य प्रख्याताः काशीस्थाः वैयाकरणाः पंडित अंबिका प्रसादोपाध्याय महाभागाः अपि कथयन्ति प्रोच्चैः प्रशस्ति शब्दैः। एवमेव ललित ललामापर नाम्ना श्री जानकी वल्लभ शर्मणा स्वकल्पितैर्नूतनैश्छन्दोभिः नवगीतस्य सूत्रधार भूतोऽयं महाकविः स्वकल्पितैर्नूतनैश्छन्दोभिः संकलितं मुक्तकं नामेदमभिनवं काव्यं पद माधुर्येणाथ गांभीर्येण रस भावादि प्राचुर्येण सहृदय हृदय चमत्कारितया चैकैकेनापि पद्येन चमत्करोति चेतांसि सचेतसाम् समुत्पादयति च सहृदयानां विदुषां चेतस्यानंद संदोहम्। अस्याभिनवा रचना पद्धतिः स्मारयति नूतनोऽयं छन्दसाम् अवतार इति भगवतो भवभूतेर्गद्यांशम्। महामहोपाध्याय महाकवि भारताचार्य श्री हरिदास सिद्धांत वागीशु शर्मणः पत्रे जानकी वल्लभ शास्त्री महाभागानां विषये यादृशं प्रशंसा वचो विलसति तदपि हरति हृदयं सहृदयानां। कीदृशं पत्रं वर्तते अवलोकयन्तु तावत् शृण्वन्तु। अद्य किल हरिदास सिद्धांत वागीश महाभागाः लिखितवन्तः सन्ति। अद्य किल श्रीमता जानकी वल्लभ शर्मणा समं समालपन् नितरामानंद संदोहन् समधिगतोऽस्मि। यस्य हि चमत्कारिणी रचना चातुरी विविध शास्त्रेषु नितान्तमेव सिद्धांत प्रकटन पाटवम् ललित पदावली माधुर्य प्राचुर्यं सर्व सुलभं स्वभाव सौंदर्यं नव यौवनेऽपि समीचीनं प्राचीन गांभीर्यं नाना गुण गरिमा च पदे पदे परिस्फुरति। आचार्य जानकी वल्लभ शास्त्री महाभागाः संस्कृत जगति गीतकार रूपे प्रसिद्धाः सन्ति। एतेषां गीतानां मार्दवं क्वचित् भक्ति रूपे क्वचित् जीवन दर्शन संस्पर्शने क्वचित् बौद्धिक विस्तारे क्वचित् उपदेशे क्वचित् प्रीति रीति समन्वये क्वचिच्च प्रकृति वर्णन निदर्शने कोमल कमल हृदयानामन्तरंगे समुल्लसति। निर्धनतावशात् कथं लोके जनाः अनाद्रियन्ते इति व्यञ्जनया कथयति कविः भक्ति भावेन। निधनोत्का विनैव वित्तमधीरा धीरा निधनोत्का विनैव वित्तमधीरा धीरा विलसन्ति हसन्ति धनेनाधीरा धीरा निर्विण्णा हन्त वसन्ति दिगन्ते वीराः निर्विण्णा हन्त वसन्ति दिगन्ते वीराः काका लाल्यन्ते हन्यन्ते कलकीराः काका लाल्यन्ते हन्यन्ते कलकीराः। युग धर्म विषये युग बोध विषये एवं वदति आचार्य चरणाः वदन्ति जीवन दर्शनस्यैका विच्छत्तिरिदानीम् अवलोकनीया। कविः कौति आहूतोऽस्मि साम्प्रतं रिङ्गदुदन्वन्तुङ्गतरङ्गैः आहूतोऽस्मि साम्प्रतं रिङ्गदुदन्वन्तुङ्गतरङ्गैः तत्कक्षं गच्छामि मूर्छितस्ताम्रदनङ्गासङ्गैः मद्वञ्चन चञ्चो त्वया कृतं सममपि नभोभिधानं पूर्णं तन्नो शून्यमद्य लोकिष्ये भूम्ने गानं पूर्णं तत् नो शून्यमद्य लोकिष्ये भूम्ने गानं। प्रेम परक गीतानां सौंदर्यं तु भृशमे विस्मारयति गीत गोविंदकारं महाकविं जयदेवम्।
सुललित पदावली प्रयोगैः एव अयमपि सुकविः अभिनव जयदेव इति विरुदा विभूषितो भूत्। विप्रलम्भ शृंगारस्य मनोहराणि चित्राणि सर्वथा पृथगेव स्थानं निर्धारयन्ति, नात्र कश्चन संदेह लवो। गोविंद गानमिति गीतस्य रमणीय कमनीय सौंदर्यं शब्दार्थ वैलक्षण्येन कथमापूरयति सहृदयानां कर्ण शष्कुलीमिति नूनमेवावलोकनीयं विद्यते। निन्दति नंदन नंदन हरिचंदन सुम पीत परागम विन्दति मंदम मंदम मंदमिलिंदीवर रागम। निन्दति नंदन नंदन हरिचंदन सुम पीत परागम विन्दति मंदम मंदम मंदमिलिंदीवर रागम। बाल वल्लवी शयकिश लय संसृत कर कमल मनंतम रास विलास हास भासित वदनम मदनं दमयन्तम। वेणुरणन रस सरस हरिण बर्हिण वृंदैरपि कामं काम्यमान मसमान मानमवमानय सखिमां श्यामं। काम्यमान मसमान मान मवमानय सखिमा श्यामं। नव नवनीत कपोल लोल लोचन लावण्य ललामं। नव नवनीत कपोल लोल लोचन लावण्य ललामं। कोमल कमल मुखी मनु चुंबन्तं मदयन्तं कामं। कज्जल मलिन नलिन नयनाहित ललित निजाधर रागम। कज्जल मलिन नलिन नयनाहित ललित निजाधर रागम। हरिमवलोकय लोल लोचने श्यामा समानुरागम। गीतादृशं विलक्षणं काव्य रचनम् आसीत् आचार्य जानकी वल्लभ शास्त्रिणः। व्यथा कथा इति शीर्षकीये गीते कथमलौकिकं सौन्दर्यं स्फुटति आत्माभिव्यक्ति व्याजेन शब्दालंकार संभार पुरस्सरम् इति दर्शं दर्शं विद्वांसोऽपि चमत्कृताः भवन्ति। प्रश्नात्मक तर्क शक्त्या स्वाभिख्यानं कथं कर्तुं शक्यते इति नूनमेव ज्ञातव्यं वर्तते एतेषां जानकी वल्लभ कविवरेण्यानां काव्यरसपानिना। चंद्रहतक प्रश्नात्मिका शैली वर्तते, अत्र तर्कात्मिका शैली वर्तते। इदानीं तच्चंद्रहतक किं वीक्ष्य विषण्णां मध्ये हससि। यमक अलंकारस्य तु निर्झरिणी प्रवहति। अत्र चंद्रहतक किं वीक्ष्य विषण्णां मध्ये हससि। किं कुर्यां नो गगने निर्मन्दाक्षो वससि। जडधिजात जड किं विलोक्यते ते हृदयस्था जडता। जडधिजात जड किं विलोक्यते ते हृदयस्था जडता। हालाहल सोदरे पिहिता हालाहलता। हताभिधान सुधाकर वमसि विशाकर विषमभृशं किम। हताभिधान सुधाकर वमसि विशाकर विषमभृशं किम। ग्राम्य दोषमिव काव्यं मे दोषाकर गुणस्पृशं किम। मुदम कुमुदाय ददासि मुदान नाम सारूप्यात्। अरविंदम मंदम मुकुलयसि पाप वैरूप्यात्। वक्तुम नो पारये रयेन व्यथा कथान्न समग्राम। संस्मार्य श्रीनिधे मया माम कुरु विफलम व्यंग्राम। श्रीनिधि उपनाम आसीत् आचार्य जानकी वल्लभ शास्त्रिणः। क्वचित् ललित ललाम इत्यपि उपनाम रूपे प्रयुक्तं वर्तते यत्र कुत्रचित्। क्वचित् श्रीनिधि इत्यपि। क्वचित् गया वास्तव्यः आसीत्, अतः गयावाल इत्यपि उपनाम उपलभ्यते यत्र कुत्रचित् गीतेषु। अस्यां गीति कवितायां मात्रिक छंदो विधान द्वारा कविना यमकालंकाराणां यादृशं सौंदर्यं प्रासारि नान्यत्र कुत्रापि साम्प्रतिके काव्ये द्रष्टुं शक्यते। श्लेष्ठ संबोधने अपि यादृशं भाव सौंदर्यं परिस्फुरति तत् सर्वथा दुर्लभमेव। मान्याः न केवलं गीतेषु प्रत्युत प्रशस्त छंदोबद्ध पद्येष्वपि कवि मूर्धन्यानां जानकी वल्लभ महाभागानां विशिष्टा दृष्टिः चमत्कुरुते मानसम्।
राष्ट्र भावना संबलिते स्वीये वंदी मंदिरे खंड काव्ये केन प्रकारेण युगबोध दिग्दर्शनं कुर्वन्ति मान्याः कविवरेण्याः इति विलोकयन्ति तावत्। आंग्ल शासने कीदृशी दुर्दशा आसीत् देशस्य इति प्रथयन्तु लिखन्ति कविवर्याः। दुग्धे दधने त्वरित कलिते हन्त हैयंगवीने, दुग्धे दधने त्वरित कलिते हन्त हैयंगवीने, मुग्धः कृष्णश्चटुल चरणश्चारयामास धेनुः, वृन्दाटव्यामिह नवगतान् साम्प्रतं पौरवृद्धाः, वृन्दाटव्यामिह नवगतान् साम्प्रतं पौरवृद्धाः, गोहिंसार्थं रचित भवनावृत्ति मार्गे वदन्ति, गोहिंसार्थं रचित भवनावृत्ति मार्गे वदन्ति। क्षुक्षामाणां श्रवण कुहरे क्रंदनं मानवानां, कारं कारं किमसि कृपणे रत्नगर्भा भवन्ति। व्यंजनया कथयति कविः, क्षुक्षामाणां श्रवण कुहरे क्रंदनं मानवानां, कारं कारं किमसि कृपणे रत्नगर्भा भवन्ति। किं पार्श्वस्थैः परिचित जलैः सप्तभिः सागरैस्तैर् लज्जा सिन्धौ कुजन निमतं मज्जनं पूर्णतस्ते, लज्जा सिन्धौ कुजन निमतं मज्जनं पूर्णतस्ते। अग्रेपि एका अन्या विच्छित्तिः देशस्य दशां प्रदर्शयन्। नग्नानेतान् तनु तनून् बालकान् वीक्ष्य सूक्ष्मम्, नग्नानेतान् तनु तनून् बालकान् वीक्ष्य सूक्ष्मम्, पौष्पं वासो विकसत दृशा महेन्द्र चापं वसाना, ज्वाला लीढा भवसि न भवारंभ विस्रंभ भूमे, व्यर्थं सृष्टं प्रथमम परम वारि पद्मोद्भवेन, व्यर्थं सृष्टं प्रथमम परम वारि पद्मोद्भवेन। मान्याः सुधियः आचार्य जानकी वल्लभ शास्त्री महाभागानां लेखनी मुक्तक काव्य रचनेपि सर्वत्रैव प्रत्यग्रत्वं विभरति। लीला पद्मम् इति मुक्तक काव्ये राधा लास्य विरचने, श्री कृष्ण लास्य विरचने वा श्रीमतां शास्त्री वर्याणां प्रतिभा तथैव विभाति, यथा भामिनी विलासे पंडित राज जगन्नाथ महाभागानां प्रतिभा नावीन्यं भजते। कांतिं मुक्तक पद्यानि श्री राधामधिकृत्य सांप्रतं प्रस्तूयन्ते। भावालंकार रस विच्छित्ति दृशा नूनमेव पाठं पाठं सहृदयानां हृदि काप्यभिनवा भक्तिधारा प्रवहमाना जायते। विषयेऽस्मिन् विद्वांसैव प्रमाणभूताः। शृण्वन्तु तावत् श्री राधा भक्ति परिपूतानि मुक्तकानि। आश्लिष्याङ्गैः समग्रैः श्रियम मदलत् पद्मकोशे निषण्णाम्, आश्लिष्याङ्गैः समग्रैः श्रियम मदलत् पद्मकोशे निषण्णाम्, पाद प्रान्ते समन्तान् मुखर मधुकरैर् बन्दिभिर्नन्द्यमाना, सौरभ्याधार धीरा नीलचल मुकुल स्रग्धरा सुप्रभाते, वाग्देवी वा परासा हरिमुख सुषमा राधिका राधिकेयम्, वाग्देवी वा परासा हरिमुख सुषमा राधिका राधिकेयम्। ज्योत्स्ना स्नाते निशीथे, ज्योत्स्ना स्नाते निशीथे, किसलय शयिते मरमरे स्निग्ध सांद्रे, ज्योत्स्ना स्नाते निशीथे, किसलय शयिते मरमरे स्निग्ध सांद्रे, चांद्रम पीयूषमाचामति चटुल चलत चंचु चंचत चकोरे, वेल्लत कल्लोल माला कल कल कलिते यामुने श्याम कूले, वेल्लत कल्लोल माला कल कल कलिते यामुने श्याम कूले, मंदम मंदम कदम्बम स्पृशति मधुमये माधवीये समीरे। एतादृशं वर्णनं वर्तते। अग्रे पश्यन्तु तावत् पद्यमेकं विलक्षणमेव पद्यं वर्तते। किं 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 किङ्किणीणां, किं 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 किङ्किणीणां कण कण रणनं कङ्कण द्वन्द्व बन्धि, श्रावं श्रावं विरावं मधुमिलन मंजु मंजीर जातम, शीला शीलालिलोलत्
करतल कलितोत्ताल तालम सहास्यम शीला शीलालिलोलत करतल कलितोत्ताल तालम सहास्यम लास्यम श्री राधिकायास तिरयतु दुरितम मानसम मानवानाम तिरयतु दुरितम मानसम मानवानाम। राधा लास्यस्य एतानि पद्यानि श्रीकृष्णमपि अभिलक्ष्य कविर्वाणी नावीन्यमेव समुपस्थापयति सुप्रचलितानुष्टुप छंदसा वाणी पीयूष निष्णाता लक्ष्मीर्लक्षण लक्षिता राधैकाधार उत्तृष्णः श्रीकृष्णः शरणं मम। राधैकाधार उत्तृष्णः श्रीकृष्णः शरणं मम। राधा माधाय निर्ध्वान्ते स्वान्ते शम्पामिवाम्बुदः उत्सृजन्नुज्ज्वल रसं श्रीकृष्णः शरणं मम। अतः परम मर्यादा पुरुषोत्तमं श्रीराममपि अभिलक्ष्यतु कविः व्यङ्ग्यात्मक शरसन्धानमपि कुरुते। श्रीरामस्य स्त्रैण्यं कथमभिव्यज्यते कविलेखन्या नूनमेव अवलोकयन्तु तावत्। प्राग यस्याः वचनेन चारु रचनेनाघानि हैमो मृगः प्राग यस्याः वचनेन चारु रचनेनाघानि हैमो मृगः सैवान्तः पुरतो न किन्तु पुरतः निष्कास्य निष्कारणं निर्माया प्रतिमां तदीय प्रतिमां यज्ञे यशश्चिन्वतो मर्यादा पुरुषोत्तमस्य पुरुषैर्मास्त्रैणता वर्ण्यताम्। मर्यादा पुरुषोत्तमस्य पुरुषैर्मास्त्रैणता वर्ण्यताम्। इदानीं रामस्यापि स्त्रैणता वर्तते, अवश्यमेव विचारणीयम् एतत्। समुपस्थिताः विपश्चित पश्चिमाः आचार्य जानकी वल्लभ शास्त्री महोदयानां पद्यानि यथा विदुषां सहृदयानां चेतांसि चमत्कुर्वन्ति तथैव एतेषां गद्यमपि सर्वथा अनवद्यं हृद्यं वर्तते। पाठं श्रीमतां कविवरेण्यानां गद्य सौष्ठवं हृदि कापि विलक्षणा एव समुद्वेलना जागर्ति। वार्तालाप प्रसंगे प्रयुक्तं गद्यं भवतु उत वा लेखन प्रसंगे प्रयुक्तं गद्यं सर्वत्रैव बाणस्य प्रागल्भ्यं सुबन्धोः श्लिष्ठत्वं दण्डिनः पदलालित्यं च संस्मार्य भृशमेव हरन्ति चेतांसि। वार्तालाप प्रसंगस्य एकं दृष्टान्तम् अवलोकयन्तु तावत्। एकदा विद्यार्थी जीवने जानकी वल्लभस्य अव्यवस्थित दिनचर्यां विलोक्य छात्रावासाध्यक्ष महोदयः स्वहस्ते दण्डं गृहीत्वा छात्रं जानकी वल्लभं दण्डयितुमुवाच। प्रतिभाप्रवेकं परिचिन्तयामि सकृदपि न सन्निकृष्टो ममात्मजेनाधिगत तत्त्वः तथापि भवन्तमश्रान्तं स्मरामि। श्रुत्वेदं छात्रेण जानकी वल्लभेन उक्तम्। मयि सानुक्रोशाः श्रीमन्त इत्यहो महीयो मे सौभाग्यम्। मयि सानुक्रोशाः श्रीमन्त इत्यहो महीयो मे सौभाग्यम्। जात्वपि नास्मि स्मर्तव्यः मतिरपथेन प्रमाता मे वातुल इव वर्ते। तथाप्यनुमतो मतिमतां धुरस्थितानां मिति किं वर्ण्यतां मम पुराकृत भागधेयम्। पावकं पवन इव मार्दवोपहितं भाषितं भावत्कं समुद्दीपयति धूमाकुलमिवात्म तेजो मेमर्ष वशमापन्नं मन्दप्रख्यम्। कथमन्यथा प्रत्न प्रथां परिहृत्य कश्चिदपि विपश्चित् मामभ्यपत्तुं पुरः पराक्रमेत। वैधेयमिवोत्पथ मास्थितमखरव गर्भधरेण पित्रा नानुमतो नन्नीति निपुणैः संवर्धितः समायातः अहमिह। एतादृशं धारासार वृष्टिरिव प्रवहमानं संस्कृतं मनोभावं च श्रुत्वा छात्रावासाध्यक्ष महोदयाः स्वदण्डं परित्यज्य चकितीभूय स्नेहभावं प्रादर्शयन् छात्रं जानकी वल्लभं प्रति
एवमेव एकदा श्री गौरी शंकर मिश्र पंडित लक्ष्मण मिश्र महाभागयोर मध्ये वार्ता प्रसंगे जानकी वल्लभ शास्त्रिणा यन्निगदितं प्रसृत प्रसंगवशात् तदपि मनोमुग्धकारी एव प्रातिभं प्राबल्यं सर्वथा अप्रतिमं च पाण्डित्यमेतेषाम् आचार्यवर्याणां समेषां हृदि परमानंद संदोहं जनयति यदा कथयन्ति शास्त्रिवर्याः स्वानुभूत्येकमात्मानं परैरसंवेद्यमनुमन्यमानाः धन्या इव धीमन्तो न येषां परिशुष्यति वाक् प्रवाहस्तर्कमरौ ब्रह्मानन्दं मोह संदोह संकुचिते विश्वस्मिन्नस्मिन् समुचित प्रतीति प्रदमिति विस्माययत्येव मन्मनः तदानन्दमयत्वमपि रोग शोक संत्रास घने भुवने गगन कुसुम सौरभ्यमिव स्मय वर्जितैः बुद्धिभिः रहसि समाधेय मर्षणीया अबोधोपहताः जन्तवः ईशोऽपि नेष्टे लुम्पितुं प्राकृतानुभवम् चक्षुश्रवसो नाकर्णयन्ति किं वेणुरन्ध्र निर्गतं प्रतिहतं रवम् माधुर्यमाचा मन्तोऽपि स्वरामृत सम्भूतं वमन्ति कटु हालाहलमेव किन्तु मन्तु कथितम् अद्रिमूर्ध्नि प्रतिष्ठितो महार्ह मुक्तामणि मंडितासने वा परार्ध्य कालया गुरु चंदन गंधम जिघ्रन् पुंडरीकावतंस सरह तट वितत जंबाल जाल जनित विगुण गंधम वा प्रबुद्धो बुद्धो वेद वेद वेदांत वेद्य विभु विरुद्धमेव अद्वारेणापि त्रिविष्टपमेव प्रविष्टः किंतु महामुनिर्मुक्ति मार्ग मृग्यमाणः एतादृशं गद्यं वाग्व्यवहारे मनोहरति स्म आचार्यपादानां विचारयन्तु विद्वांसः कीदृशाः मनीषिणः आसन् आस्माकीने संस्कृत परिकरे आचार्य जानकी वल्लभ शास्त्री रूपे एकदा 1941 तमे वर्षे काशी हिंदू विश्वविद्यालय से पुरातन छात्र सम्मेलने आध्यक्षीयं निर्वहन्तः आचार्याः प्राथमिके संबोधने यदूचुः तत्केषां न विद्वद्वरेण्यानां मनसि परमौत् भाषणारंभे एव आचार्यवर्यैः संबोधितम् आशैशवादेवासक्तोऽपि साहित्य शुश्रूषायां विरक्तोऽस्मि आसक्तोऽपि साहित्य शुश्रूषायां विरक्तोऽस्मि सम्प्रति सुर सरस्वत्याः इति हिंदी मंदिरद्वारिणे प्रतिच्छायां प्रेक्ष्य घृणा विघूर्णित घूणाकोणानां नाप्रत्यक्षम् रुचेर परिवर्तनशीलता संस्कृत ज्ञान धन यक्षेश्वराणां भवत्येव तावदुद्वेगकरी युगानुयुगानां प्रत्यहं प्रतिदिशं नव नव प्रकाशोल्लास लीला लहरिका लालसानां मादृशानां मतादृशानां कृते ततोऽहं सप्रस्त्रयमाशासे नव पलाण्डु भक्षणमिव क्षम्यं स्यादप्रिय सत्य वमन बीभत्स गंधि मद संस्कृत मुक्तु निर्गतं हतं वचः विदन्तेव विद्वांसो यदाचार्य जानकी वल्लभ शास्त्रिणः हिंदी साहित्यस्यापि महान्तः कवयः सन्ति रचनायाः प्रारंभिके काले तु संस्कृतेनैव साहित्यमरचि किन्तु कालान्तरे महाकविभिः सूर्यकांत त्रिपाठी निराला महाभागैः सम्प्रेरणया हिन्द्यां प्रवृत्ताः एकदा निराला महाशयैरुक्तम् आंग्ल भाषया जानकी वल्लभ कविं संबोधयन् neither praise nor platform in Sanskrit, so you must come in Hindi. Both are available here, and you are needed in Hindi, and Hindi is waiting for you. Nirala Mahabhaganam प्रयासेनैव आचार्य जानकी वल्लभ शास्त्रिणः हिंदी भाषायां साहित्य विरचने प्रवृत्ताः अभवन् साम्प्रतं हिन्द्यामपि एतेषां शताधिक संख्याकाः ग्रन्थाः सन्ति हिंदी ग्रन्थानामपि परिचयं दास्यामि किन्तु ततः पूर्वम् आचार्यवर्याणां संस्कृत वैभवमेवाभिलक्ष्य किञ्चित् ब्रवीमि आचार्य शास्त्री महाभागानां संस्कृत गद्यस्य पदलालित्यं प्राच्य साहित्यमित्याख्ये समीक्षात्मके ग्रन्थे दर्शनीयं वर्तते यद्यपि ग्रन्थोऽयम् अप्रकाशितः अस्ति तथापि मत्पार्श्वे आचार्येणैव प्रदत्तः एका छायाप्रतिः वर्तते
कालांतरे अस्यापि ग्रंथस्य संपादनं भविष्यतीति मे मतिः। अस्मिन् ग्रन्थे ऋतुवर्णन प्रसंगे तथैव भाव सौन्दर्यं मनो मोहयति यथा पद्य काव्ये मुनीनामपि मनः इति काव्ये हृदयावर्जकं व्यञ्जना वर्तते। पद्य गद्ययोरुभयोरपि सौन्दर्यं साम्प्रतं प्रस्तूयते भवतामामोदाय। वसन्तमभिलक्ष्य कविवर्याः पद्येन कथयन्ति शिखरिणी छन्दसा। नुदन्मल्ली वल्लीं कुसुमितवने वाति पवनः ध्वनन् धीरं धीरं पिबति मकरन्दं मधुकरः रसालं कालेऽस्मिन् विकलयति पुंस् कोकिलकुलं मधुर मन्दं मन्दं मदयति मुनीनामपि मनः मधुर मन्दं मन्दं मदयति मुनीनामपि मनः। वसंत वर्णन एव पुनरत्र गद्य लालित्यम अवलोकयन्तु सुधियः। बाल रसाल मालायां मंजरी पुंज संचर चंचरीक निजय गुंजन जीवितायां मलय वलय संजात मृदु मधुर वात मंदांदोलित नवीन किसलय दल लालितायां सुसमाधव माधवम कलम कलयन्ति कोकिलाः। वर्षा वर्णनस्यापि एका विच्छत्तिः अवेक्षणीया एव तद्वदेव। किरन्नुर्व्यां धारां विमलतरवाराम विरतं वितन्वन् तन्वङ्गी तनु मनसि मोदान् मनसिजं न गोभिर् गोविन्दो घन इह तडेद्भैः खलु यथा सखे खे खेलन् सन् खलयति मुनीनामपि मनः सखे खे खेलन् सन् खलयति मुनीनामपि मनः। पुनः गद्येन वद्ये विलोकयन्तु हृद्यं प्रावृट् सौन्दर्यमिदानीं यथा पद्ये तथैव गद्ये वैलक्षण्यम्। वेल्लज् जलधर लोकन लोल श्रीलकण्ठ स्वर नीलकण्ठ निकर कलित केका कलाप संलाप नवेंगित तरंगित तनुपादप पुंजावली सबलित महामहीघ्र समुत्तुंग श्रृंगेभ्यो निस्त्रवन निर्झर निकट झरझर कलरव मुखरित मुखी सुमुखी दूर्वा दल श्यामल साटिका जगन्नाटिका नित्यंती प्रावृट वधूरवतरति स्वयमिह समये। अयिमान्याः विद्वांसः संस्कृत गलज्जलिका लेखनेपि जानकी वल्लभ शास्त्री महाभागानां योगदानं विशिष्टं वर्तते। संस्कृत गलज्जलिका प्रयोग कर्तृषु प्रथमो वर्तते गोपाल उपासिनी महाभागाः। अनन्तरं भट्ट मथुरानाथ शास्त्री महाभागैः अरबी पारसीक छंदो विधानानुरूपं गलज्जलिका लेखनमकारि। तदनन्तरं जानकी वल्लभ शास्त्री महोदयैरपि अस्यां विधायां नावीन्यं समुत्पादि। दृष्टांत रूपे काश्चन पंक्तयः तावदुदाह्रियन्ते जानकी वल्लभ महाभागानां। निःस्वं निरात्म विश्वमिदं पाति भारतं निःस्वं निरात्म विश्वमिदं पाति भारतं
मैत्री स्पृशादृशास्ति जिताराति भारतम आधाय धवल धार मुरसितारहारवत् गंगा तरंग मध्य शिवम भाति भारतम कुसुमं न यद विकासमिदं गंधवद्भुवि कुसुमं न यद विकासमिदं गंधवद्भुवि तस्मै स्पृहां प्रदर्श्य नभो माति भारतम तस्मै स्पृहां प्रदर्श्य नभो माति भारतम दूर्वापि चंदनायते काशोपि कुश समः दूर्वापि चंदनायते काशोपि कुश समः उच्चावचम परीक्ष्य पुरो याति भारतम अग्रे सरम मनो निधाय न्यस्यते पदम अग्रे सरम पुरो निधाय न्यस्यते पदम जागर्ति मनः प्रेक्षते प्रीणाति भारतम जागर्ति मनः प्रेक्षते प्रीणाति भारतम प्रीणाति भारतम एवमेव बहव्यः गलज्जलिकाः महाकविभिः व्यरचिषत् सैव धारा साम्प्रतं विविध विच्छित्तिभिः कविभिः नूनमग्रे सार्यते इदानीमपि संस्कृत भाषायां भाषान्तरात् अनुवादोऽपि कविवरेण्याः विलक्षणाः इव अनुवाद करणे अनुवादेपि एतेषां कार्यं वर्तते कविवरेण्यानाम् एतेषाम् अनुवाद कौशलमपि सर्वथा अद्भुतमेव क्वचित् वङ्गभाषातः संस्कृते नूदनं कुर्वन्ति क्वचित् हिंदी भाषातः क्वचित् आंग्ल भाषातः हिंदी भाषायाः महाकवि पदभाजां महाप्राण निराला महाभागानां जूही की कली इति कवितायाः संस्कृतानुवाद प्रसंगोपि प्रेरक एव आचार्य वर्याणामेव संस्मरणात् अयं प्रसंगः अविकलतया वच्मि किं विरच्यत इति पृष्टः निराला महोदयेन आचार्य जानकी वल्लभो वादीत कि आजकल क्या कर रहे हैं आप, निराला जी ने पूछा। इन दिनों अंग्रेजी बांग्ला और हिंदी की मनपसंद कविताओं की संस्कृत में प्रतिध्वनि प्रस्तुत कर रहा हूं। आपकी जूही की कली अपने स्वभाव सिद्ध सौरभ के साथ यूथिका कलिका में विपरिवर्तित हो गई है। सौष्ठव का आनुपूर्वी निर्वाह संस्कृत की संस्कृति के साथ संभव न था। यह संस्कृत की संस्कृति क्या है भला, निराला ने कहा। तत्पुनः शास्त्री महाभागैः यदुत्तरम प्रादाय तन्नूनमेवावधेयम्। बला नहीं, कला है निराला जी, स्थायित्व की कला। 2000 वर्ष बीत गए, कालिदास की कविता अब भी अनाघ्रात पुष्प है। 2000 वर्ष बीत गए, कालिदास की कविता अब भी अनाघ्रात पुष्प है। भरत मुनि से पंडित राज जगन्नाथ तक वाद विवाद द्वारा यह कला शान पर चमकाई जाती रही है। भवभूति ने अचानक कविता को आत्मा की कला नहीं कहा है। संस्कृति की संस्कृति ने ही काव्य की आत्मा का अनुसंधान किया है। यह सुनकर निराला बोले, अच्छा सुनाइए, सुने, संस्कृत रेडरिंग में कैसी खिली है जूही की कली। भवन्तोऽपि विद्वांसः शृण्वन्तु तावत् यूथिका कलिका इति शीर्षकीयां कवि जानकी वल्लभेनानुदितां कविताम्। अधिविजन वन वल्लरी मान मधुरिमयी स्नेह स्वप्न वासना विमीलित विलोचना। अधिविजन वन वल्लरी मान मधुरिमयी स्नेह स्वप्न वासना विमीलित विलोचना। सोमकर कोमलतर तरुणी शयानासीत् काव्यूथिका कलिका मसृण पर्ण पर्यंके। वासंती निशासीत् तदा विप्रयोग योगिनीं विहाय वल्लभां स्वीयाम्। वासंती निशासीत् तदा विप्रयोग योगिनीं विहाय वल्लभां स्वीयाम्। वातोभिजातो दूर संस्थो व्यचरत् क्वचित् मलय निलयाद् बहिः। सहसासौ सस्मार प्रथम संग मोदन्तम्। वेपथुमत्कान्तायाः कामं कमनीय वपुः चन्द्रातप धवल दीप्तमन्यशीथिनी। अस्ति सा सुदीर्घा कविता,
इदानीं कश्चित् अंशः प्रस्तुतो मया। एवमेव महाकवि सुमित्रानंदन पंत महाभागानामपि कवितायाः अनुवादः कृतः जानकी वल्लभ महाभागे। एकम् उदाहरणं समुपस्थाप्यते तावत्। कहो कौन हो दमयंती सी तुम तरु के नीचे सोई। कहो कौन हो दमयंती सी तुम तरु के नीचे सोई। हाय तुम्हें भी त्याग गया क्या अली नल सा निष्ठुर कोई। कहो कौन हो दमयंती सी तुम तरु के नीचे सोई। हाय तुम्हें भी त्याग गया क्या अली नल सा निष्ठुर कोई। अस्य बन्धस्य अनुवादोऽपि मनोहरः वर्तते। अवलोकयन्तु शृण्वन्तु तावत्। केन कथय ताडित हृदया भूरेवं त्वमेह विरक्ता। केन कथय ताडित हृदया भूरेवं त्वमेह विरक्ता। भिन्न स्वान्ता कान्तारे कान्ते केनासि विभक्ता। भीम भूमि भृत कन्ये समसृष्टे सुषमान् दमयन्ती। भीम भूमि भृत कन्ये समसृष्टे सुषमान् दमयन्ती। त्यक्ता केन नलेन कथंकारं विपिने दमयन्ती। त्यक्ता केन नलेन कथंकारं विपिने दमयन्ती। एवमेव कवीन्द्र रवीन्द्र महाभागानां बंग भाषोपनिबद्धायाः उर्वशीति शीर्षकीयायाः कवितायाः अनुवादोऽपि विद्वद्भिः नूनमेव अवेक्षणीयः। अयि नंद नंदन वासिनी उर्वशी। अयि नंद नंदन वासिनी उर्वशी। नासि त्वं माता न वधूर नापि कन्या। अयि नंद नंदन वासिनी उर्वशी। नासि त्वं माता न वधूर नापि कन्या। गोष्ठे शांत शिथिल सरवावयवा अवतरति। स्वर्ण वर्णांचलम चंचलयन्ती प्रतीची संध्या यदा। स्वर्ण वर्णांचलम चंचलयन्ती प्रतीची संध्या यदा। तदा वनत वदना त्वं कस्यापि गेहे प्रदीपं न प्रज्वालयसि। नीरवे निशीथे च संकोच जडीकृता। दर कंपित हृदया विनत नयना। मधुर स्मित सिति कृतबिंबाधरा। प्रियस्य शयन समीपम लज्जावशं वदा त्वं नंदं नंदं नोपसर्पसि। नीरवे निशीथे च संकोच जडीकृता। दर कंपित हृदया विनत नयना। मधुर स्मित सिति कृत बिंबाधरा। प्रियस्य शयन समीपम लज्जावशं वदा त्वं मंदं मंदं नोपसर्पसि। उषसो विकासैव त्वं अनवगुंठित दर्शना कुंठिता चासि। उषसो विकासैव त्वं अनवगुंठित दर्शना कुंठिता चासि। अयि सुंदरी। एषा उर्वशी नाम्नी कविता रवीन्द्रनाथ टैगोर महाभागानां वर्तते। तस्य संस्कृत भाषायाम् अनुवादनं कृतम् आचार्यवर्यैः। एषा कविता अष्टभागात्मिका वर्तते। अष्टौ भागाः अत्र। इदानीम् एकस्यैव भागस्य अंशः प्रस्तुतः। मान्याः मनीषिणः आचार्य जानकी वल्लभ शास्त्री महाभागानां साहित्यिकं योगदानं हिन्द्यां विशिष्टमेव वर्तते। प्रायः शताधिकाः ग्रन्थाः विविधासु विधासु कविभिरेभिरलेखिषत्। आचार्य शास्त्री वर्याणां हिंदी काव्यानि सन्ति। इदानीं नामानि पठ्यन्ते तावत्। रूप अरूप, तीर तरंग, क्षिप्रा, मेघ गीत, अवंतिका, संगम, उत्पल दल, बाल लता, धूप तरी, श्यामा संगीत, हंस किंकिणी, सुर सरी, शिशिर किरण, वैशाखी, प्यासी पृथ्वी, धूप दोपहर की, सप्त पर्ण, सुने कौन नगमा प्रभृति। महाकाव्य रूपे राधा महाकाव्य प्रभूता ख्याति वर्तते। राधा महाकाव्य, राधा हिंदी महाकाव्य वर्तते। गीति नाट्य रूपे पाषाणी, तमसा, इरावती इति त्रयः ग्रंथाः। उपन्यास रूपे एक किरण सौ झाइयां, दो तिनकों का घोंसला, कालिदास, अश्वबुद्ध, चाणक्य इति प्रसिद्धाः सन्ति हिंदी वाङ्मये। कथा काव्य रूपे कानन, अपर्णा, लीला कमल, बांसों का झुरमुट, अवंतिकादयः विशिष्टा एव सन्ति।
पद्यात्मक कथा काव्य रूपेपि गाथा इत्याख्या प्रसिद्धा कृतिः वर्तते। अभिनेय काव्य रूपे अशोकवन, सत्यकाम, जिंदगी, आदमी, प्रतिध्वनि, देवी, नील झील इत्यादयः प्रसिद्धाः ग्रंथाः नाट्यग्रंथाः। ललित निबंध रूपे मन की बात जो न बिक सकी नाम्नी द्वे कृति वर्तेते। संस्मरण आत्मकथा विषयेपि स्मृति के वातायन, नाट्य सम्राट पृथ्वीराज कपूर, हंस बलाका, कर्म क्षेत्रे मरुक्षेत्रे, निराला के पत्र, एक असाहित्यिक की डायरी, अष्टपदी, नील लोहित इत्यादयः विशिष्टाः कृतयः सन्ति। संस्मरण रूपे समीक्षात्मक लेखने साहित्य दर्शन, चिंताधारा, प्राच्य साहित्य, त्रयी, महाकवि निराला, मानस चिंतन, चंडीदास, अनकहा निराला, स्थायी भाव और सामयिक साहित्य इति प्रभृतयः नैकाः ग्रन्थाः प्राकाश्य मुक्ताः प्रशस्ताश्च सन्ति साहित्ये जगति। नेदानीं हिंदी साहित्य विषये किंचित् अधिकं वक्तव्यं वर्तते, यतोहि मन्ये कालोऽतिक्रामति। तथापि हिंदी भाषायाः एकेनैव गीतेन साम्प्रतमहं विरमामि। इदानीं व्याख्यानस्य अवसायनं करिष्यामि। अवलोकयन्तु तावत् विद्वांसः हिंदी भाषायाम् आचार्यवर्याणां गीतानि कीदृशानि भवन्ति। गीतमेकं मया प्रस्तूयते तावत् आचार्याणामपि गीतमेतत् प्रियं वर्तते, प्रियमेव आसीत् इदं गीतं। हिंदी धूपतरी इति पुस्तके गीतमेतत् संकलितं वर्तते। धूपतरी वर्तते हिंदी गीतस्य संकलनम्। तीखे कांटों को फूलों का श्रृंगार बना दो तो जानूं, तीखे कांटों को फूलों का श्रृंगार बना दो तो जानूं, श्रृंगार बना दो तो जानूं। वीरान जिंदगी की खातिर कोई न कभी मरता होगा, तपती सांसों के लिए नहीं यौवन मरु तप करता होगा। फैली फैली यह रेत रेत है या है निर्जल उज्ज्वलता, फैली फैली यह रेत रेत है या है निर्जल उज्ज्वलता। निर्जल उज्ज्वलता को जलधर जलधार बना दो तो जानूं, तीखे कांटों को फूलों का श्रृंगार बना दो तो जानूं, श्रृंगार बना दो तो जानूं। मैं छाह छाह चलता आया अकलुष प्रकाश की आशा में, मैं छाह छाह चलता आया अकलुष प्रकाश की आशा में। गुमसुम जलता आया उजलूं तो लो की भाषा में, उजलूं तो लो की भाषा में। औंधा आकाश टंगा सर पे, औंधा आकाश टंगा सर पे, डाला पड़ाव सन्नाटे ने। ठहरे गहरे सन्नाटे को झंकार बना दो तो जानूं, ठहरे गहरे सन्नाटे को झंकार बना दो तो जानूं। तीखे कांटों को फूलों का श्रृंगार बना दो तो जानूं। अंतिम तावत। गिर पड़ी अचानक धरती पर, गिर पड़ी अचानक धरती पर
थी नील झील में तैर रही, गिर पड़ी अचानक धरती पर, थी नील झील में तैर रही। पहचान हवा का रुख न सकी, अंबर में थी कर सैर रही। पहचान हवा का रुख न सकी, अंबर में थी कर सैर रही। आते जाते सूरज सब दिन संध्या प्रभात को सुलगाता। आते जाते सूरज सब दिन संध्या प्रभात को सुलगाता। तुम एक सिसकती शबनम को अंगार बना दो तो जानू। तुम एक सिसकती शबनम को अंगार बना दो तो जानू। तीखे कांटों को फूलों का श्रृंगार बना दो तो जानू। श्रृंगार बना दो तो जानू। इत्युक्त्वा हम विरमामि। नमामि च पुनः पुनः भक्तां समेषाम् उपस्थितिं समवलोक्य मोमुदीति मच्चेतः। धन्यवादाः। धन्यवादाः रामविनय सिंह महोदयः। भवन्तः सम्यक् रूपेण जानकी वल्लभ शास्त्री विरचितानां काव्यानाम् उपरि अत्र आलोचनां कृतवन्तः। आलोचना प्रसंगे भवन्तः तेषां व्यक्तित्वं कथमासीत्, तेषां गुरुपरम्परा, नवगीतपरम्परायाः संस्कृते यत् नवगीतस्य परम्परायाः जनकः भवन्ति इमे जानकी वल्लभ शर्माणः। तेषां परिचय प्रसंगे भवन्तः उक्तवन्तः सिद्धेश्वर पाठक प्रभृतयः तेषां पूर्वजाः आसन्। कथम् इमे तत्र 1927 ख्रीष्टाब्दे प्रथमा मध्यमा शास्त्री 1932 ख्रीष्टाब्दे कथम् उत्तीर्णः अभवत्। अनन्तरं काशी विश्व हिंदू विद्यालये अध्ययनादिकं कृत्वा 1936 तः 38 मध्ये कथं कवि पदवीम् अलङ्चकार। अनन्तरं ते 1978 तः 1980 मध्ये पटना विश्वविद्यालयस्य अतिथि अध्यापकरूपेण कार्यं कृतवन्तः। अस्मिन् विषये भवन्तः सम्यक् आलोचितवन्तः। तेषां माता अनुपमा देवी आसीत्। 14 वर्षीय यदा जानकी वल्लभस्य वयः 14 वर्ष वयसः आसीत्, तेषां मातृवियोगः अभवत्। मातृवियोगेन व्यथितः तत्र कविः काकली काव्ये मातृवियोगस्य दुःखं तत्र वर्णितवान्। यथा कुपुत्रो जायेत क्वचिदपि कुमाता न भवति, कृष्णपक्षे अपि स शुक्लपक्षं दृष्टवान्। एवं प्रकारेण भवन्तः अत्र उपस्थापितवन्तः। तेषां पितृचरणः आसन् रामानुग्रह शरणः। ते सर्वत्र माने ते पितुः सकाशात् सर्वम् अधीतवन्तः। अतः तत्र कथं स्वपुत्रं पाठयामास अस्मिन् विषये भवन्तः अत्र सम्यक् आलोचितवन्तः। तेषां पितृचरणानां हृदयं नारिकेलफलमिव आसीत्। अत्यन्तं बहिरावरणं कठिनं परन्तु आभ्यन्तरं कोमलं कथमासीत् अस्मिन् विषये भवन्तः आलोचितवन्तः। तत्र ते जानकी वल्लभ महोदयः आजीवनं पितृभक्तः आसीत्। तेषां पितॄणां स्मृत्यर्थं मन्दिरं संस्थाप्य तत्र पूजनं कथं ते कृतवन्तः अस्मिन् विषये भवन्तः सम्यक् आलोचितवन्तः। पुनश्च जानकी वल्लभ महोदयानां पञ्चकृतयः सन्ति। तासां कृतीनाम् उपरि भवन्तः सम्यक् आलोचितवन्तः। काकली विशेषतः काकली विषये भवन्तः अत्र उपस्थापितवन्तः। संस्कृत साहित्ये गीतिकार रूपेण परिचिताः इमे अस्माकं कवयः। सर्वं विषयम् आधारीकृत्य
तत्र गीतम् इमे लिखितवन्तः। अभिनव जयदेव पदेन अपि अभिनव जयदेव नाम्ना इमे परिचिताः सन्ति। यथा जयदेवस्य पदलालित्यं तथैव जानकीवल्लभ महोदयानां पदलालित्यं कथमस्ति भवन्तः उदाहरणमाध्यमेन सुस्वरेण अत्र उपस्थापितवन्तः। तत्र व्यथा कथा इति कवितायां तत्र भवन्तः उक्तवन्तः प्रश्नात्मक तर्कात्मक शैली कथं वर्तते अत्र भवन्तः उपस्थापितवन्तः। शब्दालङ्कारस्य प्राचुर्यम् अत्र वर्तते। अनन्तरं जानकीवल्लभ महोदयानाम् उपनाम विषये भवन्तः अत्र उपस्थापितवन्तः। श्रीनिधि अथवा गयाबाल इति अपि तेषाम् उपनाम आसीत्। अनन्तरं तेषाम् अपरम् एकं खण्डकाव्यं बन्दी मन्दिरे। अत्र आङ्ग्लशासने जनानां दुर्दशा सर्वं वर्णितमस्ति। लीलापद्मं मुक्तककाव्यं तत्र भावालङ्कार रसदृष्ट्या अस्य काव्यस्य कथं वैशिष्ट्यं वर्तते भवन्तः अत्र उदाहरणमाध्यमेन सर्वं प्रतिपादितवन्तः। अनन्तरं राधिकाम् आश्रित्य कृष्णम् आश्रित्य तेषां मुक्तछन्दसा कविताम् अत्र भवन्तः उपस्थापितवन्तः। परन्तु रामस्य चरित्रम् आधारीकृत्य रामः कथं स्त्रैणः आसीत् अस्मिन् विषये तेषां कविता अपि वर्तते। अस्मिन् विषये रामस्य स्त्रैणता विषये अस्माकं समेषां चिन्ता करणीया इति भवन्तः आलोचितवन्तः। तत्र गद्यकाव्येषु बाणभट्ट इव तेषां प्रतिभा आसीत्। अत्र भवन्तः उदाहरणमपि अत्र उपस्थापितवन्तः। हिन्दी साहित्ये अपि जानकीवल्लभ महोदयानाम् अबाधा गतिः आसीत्। निराला महोदयेन प्रेरितः सन् इमे हिन्दी भाषया कविताम् अपि रचितवन्तः। संस्कृत गज्जलिका लेखने अपि इमे धुरिणः आसन्। तेषां पारदर्शिता तत्र भवन्तः अत्र उपस्थापितवन्तः। अनुवादकरणे इमे एषां वैलक्षण्यमपि परिदृश्यते। तत्र सुमित्रानन्दन पन्त महोदयानां कवितामपि इमे अनुवादं कृतवन्तः। पुनश्च रवीन्द्रनाथ टैगोर महोदयस्य उर्वशी इति काव्यस्यापि इमे अनुवादं कृतवन्तः। एतद् अतिरिक्तं जानकीवल्लभ महोदयानां हिन्दी कविता विषये तत्र भवन्तः बहु सम्यक् उपस्थापितवन्तः। तत्र वार्तालाप विषये अर्थात् वार्तालाप समिते कथं तेषां प्रतिभां उपस्थापितवन्तः अस्मिन् विषये भवन्तः सम्यक् आलोचितवन्तः। मन्ये अत्र यदि अस्माकं छात्राः जानकीवल्लभ महोदयानां यानि काव्यानि खण्डकाव्यानि मुक्तछन्दसा विरचितानि काव्यानि सन्ति तेषां काव्यानि आधारीकृत्य यदि ते गवेषणं करिष्यन्ति मन्ये छात्राः शोधछात्राः अवश्यमेव उपकृताः भविष्यन्ति इत्यत्र नास्ति सन्देहस्य लेशः। अस्तु तर्हि अस्माकम् आमन्त्रणं स्वीकृत्य भवन्तः अत्र उपस्थाय बहु समयं व्ययीकृत्य तत्र गवेषणाधर्मी प्रबन्धम् अत्र भवन्तः उपस्थापितवन्तः इति हेतोः व्यासश्री परिवार पक्षतः भवतां कृते साधुवादं कृतज्ञतां विनिवेदयामि। अहम् अत्र पश्यामि अत्र बहवः विद्वांसः मार्गनिर्देशकाः अत्र संयोजिताः सन्ति। यथा अस्माकं अरविन्द तिवारी महोदयाः अत्र उपस्थिताः सन्ति। अतनु आढ्य महोदयाः तत्र डॉक्टर सुनेली देई महोदयाः अत्र उपस्थिताः सन्ति। डॉक्टर मंजूषा चन्ने इमाः अत्र उपस्थिताः सन्ति। तत्र झारखण्डतः गतिकृष्ण पाणिग्राही महोदयाः, GS चौधरी महोदया बिहारतः, कुलदीप कुमार महोदयाः, केरलतः नारायणन नम्बोदरी महोदयाः, पूर्णचंद्र उपाध्याय महोदयाः, अस्माकं संस्कृत एक्सप्रेस रूपेण ख्याताः प्रोफेसर सत्यनारायण आचार्य महोदयाः, मातृकल्पः सावित्री सत्पथी महोदयाः, अत्र बहवः आचार्याः शोधकर्तारः मार्गप्रदर्शकाः अत्र उपस्थिताः सन्ति। अस्य कार्यक्रमस्य निर्देशकाः उमाकान्त पण्डा महोदया अपि अत्र संयोजिताः सन्ति। अत्र उपस्थितेभ्यः सर्वेभ्यः अहं व्यासश्री परिवार पक्षतः कृतज्ञतां साधुवादं धन्यवादं च विनिवेदयामि। अनन्तरम् आगामिनि भानुवासरे अस्माकं कार्यक्रमस्य विषये यदि काचित् सूचना स्यात् तर्हि इदानीम् अहम् अनुरुन्धे अस्माकं समन्वयकवर्यान् ते कृपया अत्र उपस्थापयन्तु इति।
अस्तु पुनश्च रामविनय सिंह महोदयानां कृते नैके शुभेच्छा साधुवादाः। किमर्थमिति कृते अन्तिमपर्याये यथा पायसस्य अन्तिमपर्याये यथा अत्यन्तं सुमिष्टं सारतत्त्वं तिष्ठति तथैव अस्माकं शतव्याख्यानानाम् अन्तिमपर्याये तथैव भाषणामृतम् अस्माभिः श्रुतम्। अतः वयं धन्यधन्याः। एकम् अवशिष्टम् अस्ति आगामिनि भानुवासरे तदनन्तरम् अस्माकं भारतीय ज्ञानपरम्परा इति विषयम् उल्लेख्य व्याख्यानं भविष्यति। तत्र ग्रन्थ ग्रन्थि खण्डन विमर्श येषु येषु स्थलेषु सन्देहः अस्ति तेषु तेषु स्थलेषु एव विचारः करणीयः। भवन्तः सर्वे अलङ्कारिकाः सन्ति। अहं वदामि पण्डितराज जगन्नाथः यदा शृङ्गारस्य चर्चां करोति तत्र प्राप्त सम्भोगकालावच्छिन्नत्वं सम्भोगत्वं प्राप्त वियोगकालावच्छिन्नत्वं विप्रलम्भत्वं तत्र वदति। अर्थात् यदि कश्चन दूरेपि अस्ति किन्तु यदि मानसिकस्तरे तेषां मिलनं भवति तत्र सम्भोगशृङ्गारः स्यात्। अत्र प्रश्नः भवति तर्हि मेघदूते किं स्यात्? त्वामालेख्य प्रणयकुपितां धातुरागैः शिलायां यदा वदति तदा तु जख्योपि इच्छति जक्षिणीं जक्षिणीमपि इच्छति जख्यं। मानसिकस्तरे मिलनमस्ति किन्तु तत्र विप्रलम्भशृङ्गारः अस्माभिः स्वीकृतः। पण्डितराजस्य मते तत्र तु सम्भोगशृङ्गारः स्यात्। अनेनैव प्रकारेण यत्र तु वस्तुतः ग्रन्थि अस्ति तादृश ग्रन्थि छेदनोपायानेव आविष्कुर्मः इति मनसि विचारः अस्ति। अस्तु तर्हि इदानीं शान्तिपाठस्य कालः सेप्टेम्बर् मासस्य प्रथमसप्ताहात् एव भारतीय ज्ञानपरम्पराम् उल्लेख्य व्याख्यानं भविष्यति। और सर्वेषां व्याख्यानानामपि वयं तावत् सङ्कलनं कर्तुम् इच्छामः। अतः ये अत्र व्याख्यातारः आगतवन्तः सर्वे सम्प्रार्थ्यन्ते यत् तेषां लेखः यथा कथञ्चित् पक्वरूपेण भवति अपरिपक्वरूपेण वा भवतु ते प्रयच्छन्तु। वयं तावत् एडिटिङ्ग् कृत्वा तस्य प्रकाशनं तेन प्रायशः बहुकालं यावत् छात्राणाम् एव उपकाराय स्यात्। अस्तु पण्डा महोदय सम्प्रार्थ्यन्ते इदानीं शान्तिपाठं कुर्वन्तु। प्रशान्त महोदयाय नैका शुभेच्छा धन्यवादाश्च। अस्तु पण्डा महोदय। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम देहो शांति अंतरिक्षं शांति पृथिवी शांति रापः शांति ओषधय शांति वनस्पतय शांति विश्वे देवा शांति ब्रह्म शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। सर्वे अनम्यूट कुर्वन्तु। विश्व शांति निमित्तं प्रार्थनां करिष्यामः। सर्वे भवन्तु सर्वे निरामयाः सर्वेभ्यो नमो नमः। जयतु भारतम् जयतु संस्कृतम् जयतु अनुसन्धानम् जयतु व्यासायनम्। सर्वेभ्यो नमो नमः।